ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांभरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानम्। पीताम्बरङ्करविराजितशङ्खचक्रकौमोदकी सरसिदं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् द्विषष्टितमं दशकम् इन्द्रयागविघातवर्णनम्। कदाचित् गोपालान् विहितमः सम्भारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छ को वायन् जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननु विधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणावर्षायत्तन् निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलितजीव्या हि पशवः इति श्रुत्वा वाचं पितुरै भवानागसरसं दिखेनन्दो दिखेनन्दन्नो सत्यं मघवजनिता सृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु सृष्टिं समुचितां दत्ते इत्थं तावसत्यै यदिह पशवो नः कुलधनं तथा जीव्यायासौ बलिरचलभद्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षितितले ततस्तेभ्याराध्या इति जगति तत्त्वं निजजनान् भवत्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमदधुरुच्चैः क्षितिपृते व्यधुप्रादक्षिण्यं सुभृशमणमन्नादरयुताः त्वमादशैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवन्तान् किमिह वितथं मे निगदितं निरीन्द्रो नन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रत् वीक्षिच कुपितः रक्षितुमलं समस्तानित्युक्त्वा जगृषुरखिला गोकुलजुषः परिप्रीता याथा खलु भवतु पेदा व्रजजुषः व्रजय्यावत्तावन् निजमघविभङ्गन् निशमयन् भवन्तं जानन्नप्यदि गरजसा क्रान्तहृदयः न सेहे देवेन्द्रस्त्वदुपरचितात्मोन्नतिरपि मनुष्यत्वय्यातो मधुपितविदेवेष्वविनयम् विधत्ते चेन्नष्टस्त्रिदश सदसां गोपीमहिमा ततश्च त्वं शिष्ये पशुपहत कस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिल मघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलतानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमभमभ्रे भगमनः
प्रतस्तेऽन्यैरन्तर्दहनमरुधात्यैर्विकसितः भवन्माया नैव त्रिभुवनपदे मोहयति कम् सुरेन्द्रः कृतश्चेत् द्विजकरुणया शैलकृपयाभ्यः नातङ्कोऽस्माकन् नियते इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभिदिति सञ्चिन्य निवसन् मरुद्गेहाधीश प्रणुद मुरवैरिं मम गदान् इति श्रीमन्नारायणीये इन्द्रयागविघातवर्णनं नाम 63तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ 63तमं दशकं गोवर्धनोद्धरणवर्णनम् तादृशिरे किल तक्षणमक्षतस्तनितजृम्भितकम्बिततिक्तटाः जुषमया भवदङ्गतुलाङ्गताः व्रजपदोपरिवादिधरास्त्वया विपुलकरगमिश्रैस्तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतानः पाहि पाहीति तेषां वचनमचित शृण्वन् मा बिभीतेत्यभाणिः कुलैः खलु गोत्रो दैवतं गोत्र शत्रोः विहितिमिग सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सगसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालतोभ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुकोपानधस्तात् उपनिदधदधत्ता हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुरेकहस्तेन कण्डू यति सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् गिरिरेश तु वामके करसरोरुहितं धरते चिरं किमितमद्भुतमद्रिबलन्विति त्वदवलोकिभिराकथिगोपकैः अहगधास्त्यममुष्टवटोर्गिरिं व्यथितबाहुरसावरोपयेत् इति हरिस्त्वयि बद्धविहर्हणः दिवस सप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदापदं गलित सर्वजले च घटोत्करे अपकृते मरुतां पतिः त्वदभिशङ्कितधी समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहित भूधरग प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कश्रमग इति नुतदृदशः कमलापते गुरुपुरालय पालय मां गतात्
इति श्रीमन्नारायणीये गोवर्धनोद्धरणवर्णनं नाम 3षष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुष्षष्टितमं दशकं गोविन्दपट्टाभिषेकवर्णनम्। आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गतितो निजाय वर्गाय तातेन तव प्रभावग पूर्वाधिकस्त्वय्यनुराग येषां हैथिष्ठतावत् बहुमानभारग ततोवमानोदित तत्त्वबोधग सुरादिराजः सगदिव्यगौव्याम् उपेत्य तुष्टावसनष्टगर्वग स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतोपाकृत दिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षग जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटग नाकेऽपि वैकुण्ठपतेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतु महाः पुरी त्वं त्वावारिणीं कारणमत्यरूपग ससम्भ्रमन्तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम् उपागतस्तक्षणमात्मगेहं पिता वदत्तच्चरितन्निजेभ्यः हरिविनिश्चित्य भवन्तमेतान् लोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाहप्रपूर्णकैवल्यमहापयोधौ चिरन्निमग्नाः खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते करबतरवदेवं देवकुत्रावतारे निजपदमनवाप्यन् दर्शितौ भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चषष्टितमं दशकं गोपीसमागमनवर्णनम् गोपीजनाय कथितन्नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्त्रमगसा शिशिरीकृताशे प्रापूरयो मुरळिका यमुना वनान्ते सम्मोचनाभिरुतिदस्वरमण्डलाभिः सम्मोचयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तद्दातृशङ्कमपि चित्तविमोहमापुः तागेहकृत्य निरता स्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वो विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काचिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रनादमुपकर्ण्य कृतार्धभूषाः
त्वामागता ननु तथैव विभूषिताभ्यः त एव संरुचिरे तव लोचनाय हारन्निधं बभुवि काचन धारयन्ति काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजगनस्य मुखं व्यक्तं पभाषैव मुग्धमुखी विशेषात् काचित् कुचे पुनरसच्चित कञ्चुलीका व्यामोहत परवधू विरलक्ष्यमाणा त्वामाययौ निरुपम प्रणयाति भार राज्याभिषेक विधये कलशीधरेव काचित् गृहात् किल निरेतुमपारयन्त्यः त्वामेव देव हृदये सुदृढं विभाव्य देहो विधूर्य परचित् सुखरूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्याः चारात्मना न परमात्मतया स्मरान्त्यः नायोगतः परमहंसगतिं क्षणेन तन्त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्र वदन करुणावलोकी निस्सीमकान्ति जलधिस्त्वमवेक्ष्यमाणः विश्वैक्यहृदय हर मे पवनेश रोगान् इति श्रीमन्नारायणीये गोपी समागमन वर्णनं नाम पञ्चषष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षट्षष्टितमं दशकं गोपीजनाह्लादन वर्णनम् उपयातानां सुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितौ विधातुं ऋतमतिरपिता जगाथवाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिथ कुलवधू धर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मे नीदृशः परन्दीनाः मामा करुणा सिन्धो परित्यजेत्यतिशिरो विलेपुस्ताः तासां हृदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तः यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत् सुन्दर यमुना तटान्तवीथीषु गोपी जनोत्तरीयैः आपादितः संस्थरोऽन्यशीर्दस्त्वं सुमधुर नर्मालफणैः करसङ्ग्रहणैश्च चुम्बिनोल्लासैः गाढालिङ्गनसङ्घैः त्वमङ्गनालोकमाकुली चक्रुषे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरस विवशः स्वान्तानां कान्त सुब्रुवाम तदाह गन्धलित गर्मलेशं कृन्द मृदुस्मेर वक्त्रपाथोजं नन्दसुतत्वान् द्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः विरगेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधा तुङ्गभयोधर साधु परीरम्बलोलपात्मानम् आराधये भवन्तम् पवनपुराधीश शमय सकल गतान् इति श्रीमन्नारायणीये गोपीजनाह्लादन वर्णनं नाम षट्षष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तश भगिनी ரீட் பண்ணுங்க தனலட்சுமி भगिनी 67 67 படிங்க भगिनी தனலட்சுமி भगिनी अथ
सप्तषष्टितमं दशकं भगवति स्थिरोधानादिवर्णनम् स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापूर्मदमम्बुजाक्ष्यः निलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्दतिरोगितो भूः राधाभिधां तावद जातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरम् तया सगस्वैरविहारकारी तिरोगिते तत्त्वयि जाततापाः समं समेता कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापोर्भगवन्न पारम् हाच्यूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो कृतयैकचोरः प्रवणाविलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो समेप्य पुरो ममेत्याकुलमालपन्ती त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणीचकार त्वदात्मिकास्ता यमुना तटान्ते चक्रुखिलचेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां तदृशुश्च राधां ततः समन्ता विपिने समन्तात् तमोऽवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृशौ विलेपुश्च जगुर्जुगुणांस्ते तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्ध सन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किन्न चक्रुः प्रमदातिभारात् सत्वं गदात् पालय मारुते तेष इति श्रीमन्नारायणीये भगवतस्थिरोधानादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते தனலட்சுமி when 68 படிங்க अथ षष्ठीतमं दशकं गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजेक्षण अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां तधुः कृष्णा त्वत्पुरोगताः तदनु काचन कृष्णा त्वत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्तुषीचिरम् तव विभो परा कृष्णा कोमलं भुजं निजगलान्तरे कृष्णा पर्यवेष्टयत्
गलसमुद्गतं कृष्ण प्राणमारुतं प्रतिनिरुन्धतीव कृष्ण हरिहर्षुलाम् अपगदत्रपा कृष्ण कापि कामिनी तव मुखाम्बुजात् कृष्ण पूगचर्वितं प्रतिगृह्य तत् कृष्ण वक्त्रपङ्कजे निधदती कदा कृष्ण पूर्णकामताम् विकरणो वने कृष्ण संविहाय माम् अपगतोऽसि का कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्ण तावदेकया सजललोचनं कृष्ण वीक्षितो भवान् इति मुदाकुलः कृष्ण वल्लवी जनैः सममुपागतः कृष्ण यामुने तटे मृदुकुचाम्बरः कृष्ण कल्पितासने घृणभासुरे कृष्ण पर्यशोभताः गतिविधा कृपा कृष्ण केऽपि सर्वतः धृतदयोदयाः कृष्ण केचिदाश्रिते कतिचिदीदृशः कृष्ण मातृदेष्वपि यभिगितो भवान् कृष्ण वल्लवी जनैः अयि कुमारिका रथेनैव शङ्क्यताम् कठिनतामयी रथे प्रेम कातरे मयि तु चेतसो रथे वेणुवृत्यये कृतमिदं मयेति रथे ऊर्चिवान् भवान् अयि निशम्यतां रथे जीववल्लभाः प्रियतमो जनो रथे नीदृशो मम तदिगरम्यतां रथे रम्ययामिनीष्वनुपरोधमिति रथे आलपो विभो इति गिराधिकं कृष्णं मोदमेधुरैः व्रजवधूजनैः कृष्ण साकमारमन् कलितकौतुकः कृष्ण रासखेलने गुरुपुरीपते कृष्ण पागिमाङ्गतात् इति श्रीमन्नारायणीये गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनसप्ततितमं दशकं रासक्रीडावर्णनम् केशभाषधृतपिञ्चिका वितति सञ्चलन्मकरकुण्डलम् आनजालवनमालिका ललितमङ्गरागघनसौरभम् भीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदं शुमनि नूपुरम् रासकेलिपरिभूषितं तव किरूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले तपरिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरारमण सञ्चरन् मञ्जुळान्तदनुरासकेलिमयि चुञ्चनाभ कञ्चनाभ समुपादधाः वासुदेव तव भासमानमिह रासकेल रससौरभम् दूरतोऽपि खलु नारदा गतितमाकलय्य कुतुकाकुला वेशभूषण विलास पेशल विलासिनी शतसमावृता नाकतो युगपदागता वियति वेकतोऽथ सुर मण्डली वेणुनाद कृतदान कलगान रागगतियो जनालोभनीय मृदु पादपात कृततालमेलन मनोहरम्
पाणि संक्वनित कङ्कणं च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसदम्बरं स्पर्धया विरचितानुगानकृततारतार मधुर स्वरे नर्तने ललिताङ्गहार लुलिताङ्गहारमणभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समबलं पदे स्म तव तान्ति भारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारगणसौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुकुल काङ्कुरा कापि गण्डभुवि सन्निधाय निज गण्डमतुलितकुण्डलम् पुण्यपूरनिधिरन्भवाप तव भूतचर्वितरसामृतम् इन्दिरा विहृतिमन्दिरं भुवनसुन्दरं किनटनान्तरे त्वामवाङ्गनाः किमुन सम्मदोन्मददशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्म सम्मदरसाकुलाः सदसि केवलं नडुतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बगन्धि विविलम्बितं किमपरं ब्रुवे मोदसीनि भुवनौ विलाप्य विहृतिं समाप्य च ततो विभो केलिसमृदितनिर्मलाङ्गनव घर्मलेश शुभकात्मनां मन्मथा सहनचेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिराधितमारवीर परमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विकृतु व्यथाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनि शतविमोहनम् कामिनीरिति हि यामिनीषु खलु कामनीयगनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहु मानयन् भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि मां भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि मां भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि माम् इति श्रीमन्नारायणीये रासक्रीडावर्णनम् एकोनसप्ततितमं दशकम् अथ सप्ततितमं दशकं सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं च इति त्वैरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिकाकमितुरम्बिका कानने समेत्य भवता समन्निशि निषेव्य दिव्योत्सवम् सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमतोल्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदेद्यपति पाहि पाहीति तैः तथा खलु पदा भवान् समुपगम्यपस्पर्शतम् बभौ स निजान्तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम्
मुनीन् क्वचिदपाहसन्त हि व्यथुर्वाहसम् भवत्पदसमर्पणादमलताङ्गतोऽस्मीत्यसौ स्तुवन्निजपदैययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः स किल शङ्खचूडो बलाः अधित्रुतमनुद्रतस्तमतमुक्तनारीजनम् रुरोचितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च दिनेषु सहृजुज्जनैः सह वनेषु लीलापरम् मनोभव मनोहरं रसितवेणुनादामृतम् भवन्तममरीदृशाममृतपारनादाङ्गिनम् विचिन्त्य किमुनालपम् नालपन् विरहतापिता गोपिताः भोजराजपृथकस्त्वथ कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिदादः तिष्ठते स्म भवते वृषरूपी शाक्वरोऽथ जगदि धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्य पशूनां छन्दसान्निधिमवाप्य भवन्तम् तुङ्गशृङ्खमुखमाश्वभियन्तम् सङ्गृह्य रभसादभियन्तम् भद्ररूपमयि दैत्यमभद्रम् मर्दयन्नमदयः सुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्याम् भर्दते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकानि परिधावत दूरम् वीक्ष्यतामयमिहोक्ष विभेदी इत्थमातसहितैः सह गोपैः गेहगस्त्वमवात पुरेश इति श्रीमन्नारायणीये सुदर्शनशापमोक्षवर्णनम् शङ्खचूडवधवर्णनम् वृषभासुरवधवर्णनम् चेति सप्ततितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकसप्ततितमं दशकम् केशीवधवर्णनं व्योमासुरवधवर्णनं च यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेषि तुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षैः नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वां तार्क्ष्यार्पिताङ्ग्रेस्तव ताक्ष्य एषः चिक्षेप वक्षो भुवि नाम पादं भृगोः पदाघातगताङ्निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलन्त्राक् अमुञ्च चिक्षेपिथ दूरदूरं सम्मूर्छितोऽपि द्युतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतधीश्च वाहादण्डन्यधास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवः केशव नामधेयं कंसाय ते
सुतत्वमुक्त्वा तन्त्वद्वधोक्तं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपं त्वां मयात्मजप्राप दुरन्तमायः व्योमाभिधो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विदैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलाव्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेशपायाः इति श्रीमन्नारायणीये केशिवधवर्णनं व्योमासुरवधवर्णनं चेति एकसप्ततितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्विसप्ततितमं दशकम् अक्रूरस्य गोकुलयात्रावर्णनम् कंसोऽथ नारदगिराव्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयस्य हि गान्धिनेयम् आहूय कार्मुकमखचल्लतो भवन्तम् आनेतुमेन महिनो दहिनाथ शायिन् अक्रूर एष भवदङ्घ्रिप परश्चिराय त्वदर्शनाक्षं मनः क्षितिपालभीत्या तस्यान्ययैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृति भवतो निवासं गच्छन् मनोरथगणास्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृक्ष्यामि किं स्विदपि नाम परिष्वजेयं किंवक्ष्यते स खलु मां क्वनु वीक्षितस्ताम् इत्थं निनाय स भवन्नयमेव मार्गं भूय क्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किङ्किन्दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाता एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानः गच्छन् भवद्भवन सन्निधिमन्वयासीत् तावद्ददर्श पशुदोह विलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तर् ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवान् ददर्श दूराद्रतास्त समवरुह्य नमन्तमेनम् उत्थाय
उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहन्निनेय नन्देन साकममिता धरमर्चयित्वा तदुदितान्निशमय्य वार्ताम् गोपेषु भूपतिनिदेशकथान् निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनो राधागृहे तु भवने किमु मैत्रविन्दे दूतो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः इति श्रीमन्नारायणीये अक्रूरस्य गोकुलयात्रावर्णनं नाम द्विसप्ततितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिसप्ततितमं दशकं भगवतो मधुराप्रस्थान वर्णनं निशमय्यता तवातयानवार्तां वृषमाता पशुपालबालिकास्ताग किमिदं कदन्वितीमाः समवेदा परिदेविदान्य कुर्वन् करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्य नाथाः वदन किमु दैवमेवमासीत् इति तास्त्वदत्कदा मानसा विलेपुः चरमप्रहरे प्रदिष्टमानः सह मित्रमण्डलैश्च परितापभरं निदम्बिनीनां शमयिष्यन् व्यमुदन् सखाय मेकम् अचिरादुपयामि सन्निधिवः भविता साधु मयैव सङ्गमक्षीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकाशीः सवेशादभरं सयाचमुच्चैः अतिदूरौ वनिताभिरीक्ष्यमानः मृदु तद्दिशि पादयन्न पाङ्गान् सबलो घोररथेन निर्गतो भोः अनसा बहुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमार्तमृगौ विषण्णवृक्षं समतीतो यमुना तडीम यासीः नियमाय निमज्जवारि वारिणि त्वाम् अभिवीक्ष्य तरतेऽपि गान्ति नेयः विवशोचने किन्विधौ विभोस्ते ननु चित्रं तवलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे कदाम्बुजैः स्फुरन्तं सुरसिद्धौ गपरीतमालु लोके सतता परमात्मसौख्यसिन्धौ विनिमग्न प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः
अणुवृद्ध्या पुलकावृतो यतौ त्वां किमु शीतलीमामहाञ्जले यत् पुलगोऽसाविति चोदितेन तेन अधिहर्षनिरुदरेण सार्धम् रथवासि भवनेश पाहि मां त्वाम् इति श्रीमन्नारायणीये भगवतो मधुरा प्रस्थानवर्णनं नाम 370तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुस्सप्ततितमं दशकं भगवतो मधुरापुरी प्रवेशवर्णनम्। सम्प्राप्तो मधुरादिनाथ विगमे तत्रान्तरस्मिन् वसन् आरामे विहितशण सखि जनैर्यात पुरीमीक्षितुम् प्रभो राजपदं चिरश्रुतिधृतव्यालोककौतुकस्त्रिये पुंसोद्यगण्यपुण्यनिकलै राकृष्यमाणो नु किम् त्वत्पादाद्युतिवः सकराग सुभागास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पतो धरर रुचो लोलाभवत् दृष्टिवत् हारिण्यस्तुवतुरस्थली वदयिते मन्तयिस्मिन् प्रौढिवते नैर्मल्योल्लसिता कचौख रुचिवत् रजात् कलापाश्रिताः तासामालकयन्नपाङ्ग बलैर्मोदं प्रकाशद्भुतव्यालोलेषु जनेषु तत्र रजगं कच्चित्पटी प्रार्थयन् कस्ते दास्यति राजक्रीड वसनै याहिति ते रोदितः सद्यस्तस्य करेण शीर्षमकृता सोऽप्ययाप पुष्याङ्गतीं भूयो वायकमेकमायत मतिन्तोषण वेशोचितं ताश्वांसं स्वपदन् इनेत्थ सुकृतं को वेद जीवात्मनां मालाभिस्तवगैस्तवैरपि पुनर्माला कृता मानितः भक्तिं तेन वृतां दिशि शितपरालक्ष्मीं च लक्ष्मीपते कुब्जामब्ज विलोचनां पदि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गराग मददातस्य महान्तं कृति चित्तस्तामृजुतामथ प्रतयितुं गात्रेऽपि तस्य स्फुटं गृह्णन् मञ्जुकरेण तामुदनन्यस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्ययन्यपापजनाः यत्किञ्चिददते स्म सत्यनुगुणुन् ताम्बूलमाल्यातिकं गृह्णान कुसुमानि किञ्चन
स्तदा मार्गे निबद्धाञ्जलिः नादिष्टं वदः यतोऽद्य विमूलाम् आर्तिं व्रजापि प्रभो एष्या भीति विमुक्तयापि भगवनालेपदात्रयतया दूरात् कादरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागम देवकी वक्षोज प्रहलत् पयोरसमिषात् त्वत्कीर्तरन्तर्गता आविष्टो नगरी महोत्सववतीं गोदण्डशालां व्रजन् माधुर्येण नो तेजसानु पुरुषै दूरेण दत्तान्तरः स्नग्भिर्भूषित मार्चितौ वरधनुर्मामेति वादात् पुरः प्रहृह्ना समरोपय किल समाग्राक्षिर बाङ्क्षिरमे स्वकंसक्षपणोत्सवस्य पुरतः पराम्य दुर्योपमः सा चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयम् कंसत्यापि च वेषदोस्तुतितः क्रोदण्डगण्डद्वयी चण्डां व्याहृतरक्षी पुरुषरवैरुत्कूलितो भूत्वया चिष्टैर्दुष्टा जनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् स्वयंगतो वादिकां श्रीदाम्ना सकरादिका विरजन् खेदं वदन् प्रस्वपन् आनन्दन् तव तारकार्य घटनाद्वरदेश संरक्ष्य माम् इति श्रीमन्नारायणीये भगवतो मधुरापुरी प्रवेशवर्णनं नाम चतुःसप्ततितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चसप्ततितमं दशकं कंसवधवर्णनम्। प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौदाधिरूढे त्वमपि सह बलस्तानुगश्चारुवेशः रङ्गद्वारङ्गतो भूकुपितकुवलया पीडनागावलीढम् पापिष्ठापेहि मार्गाद्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदादधिकजवजुषा हस्तिनाग्रह्यमाणः केलीमुक्तोऽथ गोपी कुचकलसशिरस्मद्दिनं कुम्भमस्य व्याहत्यालीयथा त्वञ्चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम्
क्रीडन्नापात्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादात्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानन्दन्तमं सेयुतमथ हलिना रङ्गमङ्गाविसन्तम् त्वामङ्गल्याङ्गभङ्गीरभसरितमनो लोचना वीक्ष्य लोका हंहो धन्यो हि नन्दो न हि पशुपालाङ्गनानो यशोद नो धन्ये क्षणात्मत्रिगतिद्वयमीवेति सर्वे सशंसुः पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषुत्यव्यलासीन खलु बहुजनैस्तावदानुवेदितो भूः दृष्ट्वा तत्त्वान्तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दाविपापा सरसमभिजगुत्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनुर्पगिरा मुष्टिको मुष्टिशाली त्वां रामं चापि भेदे झटजटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतान् तत्र चित्रम् नृत्यो प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हाधिकष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्राक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरन्तं करोद्धामणविगलदशुं बोधयामासितोर्व्याम् इष्टो भून्मुष्टिको विद्रुतमतः हलिना नष्टशिष्टैदधावे कं सत्संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄन् तान् आहन्तु व्याप्तमूर्ते तव च समशिषद्दूरमुत्सारणाय दृष्टो दुष्टोऽक्षिभिस्त्वङ्गगरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निस्थिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् तुल्यापाते तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायुध्यं त्वद्वदोत्था परमपरमियौ वासना कालनेमेः तद्भ्रातॄनष्टपिष्ट्वा द्रुतमतपितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममरगुरोराप्तनीतिं सखायम् लब्ध्वा तुष्टो नगर्यां पवनपुरपतेरुन्धिमे सर्वरोगान् इति श्रीमन्नारायणीये कंसवधवर्णनं नाम पञ्चसप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षट्सप्ततितमं दशकम् उद्धवदूत्यवर्णनम्। गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञत्वं सहमुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टय्यमनिलयनादारुतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् स्मृत्वा पशुपशुदत्तप्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशत प्राहिणोरुद्धवन्तम्
किञ्चामुस्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रथिमपि शुनङ्को कुलं प्राप्य सायं त्वद्वार्ताभिर्बहुतरमयामास नन्दै यशोदा प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरन् त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं नृत्वा स्मृत्वा तव विलसतन्यच्चका नृत्वा स्मृत्वा तव विलसतान्युच्चकैतानि तानि रुद्धा लाभा कथमपि पुनर्गद्गदा वाचमूचुः सौजन्यादीन् निजपरभितामप्यलौ विस्मरन्त्यः श्रीमन्तिं त्वं पितृजनकृते प्रेषितो निर्दयेन वासौ कान्तो नगरसुदृशां आहरेनाथ पायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानां मादानां कुहकवचसां विस्मरेत् कान्तकावा रासक्रीडालुलितललितौ विस्लथत्केशपाशं मन्दोद्भिन्नस्रमजलकणल्लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वं विलेपुः एवं प्रायैर्विवशवशनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत्सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत्तानिति द्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तेव प्रसरति मिथः सैव चोत्वापलापाः चेष्टा प्रायत्वदनुकृतयत्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकौ विस्मयादुद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैव ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्यादेव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थौ वादैररमयदयन् त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढतात् भवान् मातु खेदः ब्रह्मानन्दे मिलति न चिरा सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरा शोकरिन्निर्व्यतास्थाः एवं भक्तिः सकलभुवने नीक्षिता न श्रुता वा किंहात्रौघै किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवन्तं दृष्ट्वा हृष्टो गुरुपते पाहि मामामयौघात् इति श्रीमन्नारायणीये उद्धवदूत्यवर्णनं नाम षट्सप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।